प्रतिभा भगिनी श्रूयते वा? श्रूयते महोदय, श्रूयते। तत्र तत्र वारिवर्गे कुत्रपर्यन्तम् आगतं भगिनि? करतोय सदा नीरा बाहुदा सहितवाहिनी तावत्। नामलिंगानुशासनं नाम अमरकोशः यस्य ज्ञानदया सिन्धो रगाधस्य नघा गुणाः सेव्यतामक्षयो धीरा सश्रियै चामृताय च। अथवारिवर्गः शतद्रुस्तु शुतुद्रिस्यात् शतद्रुस्तु शुतुद्रिस्यात् शतद्रुस्तु शुतुद्रिस्यात् विपाशातु विपाट स्त्रियाम् विपाशातु विपाट स्त्रियाम् विपाशातु विपाट स्त्रियाम् शोणो हिरण्यवाहः स्यात् शोणो हिरण्यवाहः स्यात् शोणो हिरण्यवाहः स्यात् कुल्याल्पाकृत्रिमा सरित् कुल्याल्पाकृत्रिमा सरित् कुल्याल्पाकृत्रिमा सरित् शरावती वेत् तदस्ति वा? शरावती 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 वेत्रवती शरावती वेत्रवती शरावती वेत्रवती चंद्रभागा सरस्वती चंद्रभागा सरस्वती चंद्रभागा सरस्वती कावेरी सरितोन्याश्च कावेरी सरितोन्याश्च कावेरी सरितोन्याश्च सम्भेदः सिन्धु संगमः सम्भेदः सिन्धु संगमः सम्भेदः सिन्धु संगमः द्वयोः प्रणाली पयसः द्वयोः प्रणाली पयसः द्वयोः प्रणाली पयसः
पदव्यान्त्रिषु तूत्तरौ पदव्यान्त्रिषु तूत्तरौ पदव्यान्त्रिषु तूत्तरौ देविकायां सरैव्यां च देविकायां सरव्यां च देविकायां सरव्यां च भवेदाविकसारवौ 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 सौगन्धिकं तु कल्हारम् सौगन्धिकं तु कल्हारम् सौगन्धिकं तु कल्हारम् कल्हारं वा कह्लारं वा महोदय कल्हारम् इति वदामः कह्लारम् इति तदस्ति कल्हारम् इति मया उक्तं किल आं महोदय तद् अभ्यासवशात् मया उक्तं प्रायः तदेव समीचीनं स्यात् इति भाति तत्र कह्लारम् इति अस्ति तत्र प्रह्लाद प्रह्लाद तस्य विषये अस्ति विदुषाम् अभिप्रायः अस्तु महोदय अस्तु तद्विषये अहं विचिन्त्य वदामि अस्तु अहं यदस्ति तद् वदामि अनन्तरं तद् पश्यामः सौगन्धिकं तु कह्लारम् सौगन्धिकं तु कह्लारम् सौगन्धिकं तु कह्लारम् तत्र एकनिमिषं पुस्तके पश्यन्तु किम् अस्ति कल्हारम् अस्ति वा कह्लारम् अस्ति बेरे in some other book there might be kalharam because I have studied it as kalhara. अस्तु महोदय I will clarify that tomorrow because I remember the kalharam embedded into my brain. Let me see how it सौगन्धिकं तु कह्लारम् सौगन्धिकं तु कह्लारम् सौगन्धिकं तु कह्लारम् हल्लकं रक्तसन्ध्यकम् हल्लकं रक्तसन्ध्यकम् हल्लकं रक्तसन्ध्यकम् स्यादुत्पलं कुवलयम् स्यादुत्पलं कुवलयम् स्यादुत्पलं कुवलयम् अथ नीलाम्बुजन्म च अथ नीलाम्बुजन्म च अथ नीलाम्बुजन्म च इन्दीवरं च नीलेऽस्मिन् इन्दीवरं च नीलेऽस्मिन् इन्दीवरं च नीलेऽस्मिन् सिते कुमुदकैरवे सिते कुमुदकैरवे सिते कुमुदकैरवे शालूकमेषाङ्कन्दः स्यात् शालूकमेषाङ्कन्दः स्यात् शालूकमेषाङ्कन्दः स्यात् वारिपर्णीतु कुम्भिका वारिपर्णीतु कुम्भिका वारिपर्णीतु कुम्भिका जलनीलीतु शैवालम् जलनीलीतु शैवालम् जलनीलीतु शैवालम् शैवलोथ कुमुद्वती शैवलोथ कुमुद्वती शैवलोथ कुमुद्वती कुमुदिन्यान्नलिन्यान्तु कुमुदिन्यान्नलिन्यान्तु कुमुदिन्यान्नलिन्यान्तु
बिसिनी पद्मिनी मुखाः बिसिनी पद्मिनी मुखाः बिसिनी पद्मिनी मुखाः तत्र विसिनी इति अस्ति बिसिनी भवितव्यं तत् वापुंसि पद्मं नलिनं वापुंसि पद्मन्नलिनं वापुंसि पद्मन्नलिनम् अरविन्दं महोत्पलम् अरविन्दं महोत्पलम् अरविन्दं महोत्पलम् सहस्रपत्रं कमलं सहस्रपत्रं कमलं सहस्रपत्रं कमलम् शतपत्रं कुशेशयम् शतपत्रं कुशेशयम् शतपत्रं कुशेशयम् पङ्केरुहन्तामरसम् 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 सारसं सरसीरुहम् सारसं सरसीरुहम् सारसं सरसीरुहम् विसप्रसूनराजीव बिसप्रसूनराजीव बिसप्रसूनराजीव पुष्कराम्भोरुहाणि च पुष्कराम्भोरुहाणि च पुष्कराम्भोरुहाणि च पुण्डरीकं सिताम्भोजमथ रक्तसरोरुहे पुण्डरीकं सिताम्भोजमथ रक्तसरोरुहे पुण्डरीकं सिताम्भोजमथ रक्तसरोरुहे रक्तोत्पलं कोकनदम् रक्तोत्पलं कोकनदम् रक्तोत्पलं कोकनदम् नालो नालमथा स्त्रियाम् नालो नालमथा स्त्रियाम् नालो नालमथा स्त्रियाम् मृणालं विषमब्जादिकदम्बे षण्डमस्त्रियाम् मृणालम्बिसमब्जादिकदम्बे षण्डमस्त्रियाम् मृणालम्बिसमब्जादिकदम्बे षण्डमस्त्रियाम् करहाटः शिफाकन्दः करहाटः शिफाकन्दः करहाटः शिफाकन्दः जल्कः केसरोस्त्रियाम् किञ्जल्कः केसरोस्त्रियाम् किञ्जल्कः केसरोस्त्रियाम् संवर्तिकानवदलम् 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 बीजकोशो वराटकः बीजकोशो वराटकः बीजकोशो वराटकः उक्तं स्वर्व्योमधिकालधीशब्दादिसनाट्यकम् उक्तं स्वर्योमधिकालधीशब्दादिसनाट्यकम् उक्तं स्वर्व्योमधिकालधीशब्दादिसनाट्यकम् पातालभोगिनरकं वारिचैषाञ्च सङ्गतम् पातालभोगिनरकं वारिचैषाञ्च सङ्गतम् पातालभोगिनरकं वारिचैषाञ्च सङ्गतम् नित्यमरसिंहकृतौ नामलिङ्गानुशासने
स्वरादिकाण्डः प्रथमः साङ्ग एव समर्थितः इत्यमरसिंहकृतौ नामलिङ्गानुशासने स्वरादिकाण्डः प्रथमः साङ्ग एव समर्थितः इत्यमरसिंहकृतौ नामलिङ्गानुशासने स्वरादिकाण्डः प्रथमः साङ्ग एव समर्थितः उत्तमम् उत्तमम् So I think you all understood that with the completion of Vari Varga, the Prathama Kanda is completed. So in the Prathama Kanda, which are the Kandas which are told is the Samapti, which say the Swar Vyomni, Swarga Varga, Vyoma Varga, Dig Varga, Kala Varga, Dhi Varga, Shabdadi Varga, Sanatyakam, Natya Varga, Patala Bhogi Varga, Naraka Varga, Vari Varga. So these are the Vargas in Prathama Kanda. This is what it says. Now we will people who want to chant can chant for some time. From tomorrow, tomorrow is Paurnami. Okay, we can take only on first day. Will not take. So let us do one thing. Let us revise the Vari Varga Samudrobdhira Kuparaha. That entire Varga we will revise first, because we are directly getting into the Agrima Bhaga without repeating the previous Bhagas. Therefore, I am worried that Vari Varga we will all forget. So let us chant Vari Varga. People who want to chant Vari Varga, who are comfortable chanting Vari Varga, please raise your hand. So let me start with Daksha. Daksha. महोदय अथ Vari Varga. अथ वारिवर्गः समुद्रोऽभिरकूपारः पारावारसरित्पतिः उदन्वानुदधिः सिन्धुः सरस्वान् सागरोर्णवः रत्नाकरो जलनिधिः यादः पतिरपां पतिः तस्य प्रभेदाः क्षीरोदः लवणोदस्तथा परे आपस्त्रिभूम्नि वार्वारि सलिलं कमलं जलं पयः कीलालममृतं जीवनं भुवनं वनं कबन्धमुदकं पाथः पुष्करं सर्वतोमुखम् अम्भोर्णस्तोयपानीय नीरक्षीराम्बुशम्बरं मेघपुष्पं घनरसः त्रिषद्वे आप्यममयं भङ्गस्तरङ्ग ऊर्मिर्वा श्रियां वीचिदथोर्मुषु महत्सुल्लोलकल्लोलौ स्यादवर्तोऽम्भसाम्भ्रमः पृशन्ति बिन्दुपृशताः उमांसो विपृशस्त्रियां चक्राणि पुटभेदा स्युः भ्रमांश्च जलनिर्गमाः कूलं रोधश्च तीरं च प्रतीरं च तटन्त्रिषु पारावारे परार्वाची तीरे पात्रं तदन्तरम् द्वीपोस्त्रियामन्तरीपं यदन्तर्वारिणस्तटं तोयोत्थितं तत्पुलिनं सैकतं सिकतामयं ऋषद्वरस्तु जम्बालः पङ्कोस्त्रीषादकर्दमौ जलोच्छ्वासाः परीवाहाः कूपकास्तु विदारकाः नाव्यन्त्रिलिङ्गं नौ तार्ये स्त्रियां नौ स्तरणिस्तरिः उडुपं तु प्लवः कोलः स्रोतोऽम्बुसरणं स्वतः धन्यवादः रक्षा भगिनी, अतीव समीचीनतया उक्तवती. धन्यवादाः. धन्यवादः.
वेंकटराघवन महोदय। वेंकटराघवन। नमस्कार सर। उडुपन्तु प्लवकोलः उडुपन्तु प्लवकोलः स्रोतोऽम्बुसरणं स्वतः आतरस्तरपण्यं स्यात् द्रोणी काष्ठाम्बुवाहिनी साम्यात्रिकः पोतवणिः कर्णधारस्तु नाविकः नियामकाः पोतवाः कूपको गणवृक्षकः नौकादण्डक्षेपणी स्यादरित्रं केनिपातकः अभ्रिस्त्रीकाष्ठकुद्दालः सेकपात्रं तु सेचनम् यानपात्रं तु पोतोऽब्धिभवे त्रिषु समुद्रियं क्लीबेर्धनावं नावोर्धे तीतनौकेतिनु त्रिषु त्रिष्वादाधात्मसन्नोच्चः कलुषो नच्च आविलः निम्नं गभीरं गम्भीरम् उत्तानं तद्विपर्यये अगाधमतलस्पर्शे कैवर्ते दाशधीवरौ आनायः पुंसि जालं स्यात् क्षणसूत्रं पवित्रकं मत्स्याधानी कुवेणी स्यात् बडिशं मत्स्यवेधनम् पृथुरोमादशो मत्स्यो मीनो वैसारिणोण्डचः विसारः शकली चाथ गडकः शकुलार्भकः सहस्रदंष्ट्रः पाटीन उलूपी शिशुकः समौ नलमीनश्चिलिचिमः प्रोष्टीतु शफरीद्वयोः क्षुद्राण्डमत्स्य सङ्गातः पोथाधानमसोजषाः रोहितो मद्गुरश्चालो राजीवः शकुलस्तिमिः तिमिङ्गलादयश्चाथ यादांसि जलजन्तवः तद्भेदास्युषुमारोद्रशङ्कवो मकरादयः स्यात्कुलीरः कर्कटकः कूर्मे कमटकच्छपौ ग्राहो बहारो नक्रस्तु कुम्भीरोऽथ महीलता गण्डोपतः किञ्चुलको निहाका गोधिका समे रक्तपातु जलोकायां स्त्रियां भूम्नि जलोकसः मुक्ता स्फोटस्त्रियां शुक्तिः शङ्कः स्यात् कम्बुरस्त्रियौ क्षुद्रशङ्काः शङ्खनकाः शम्भूका जलसुप्तयः बेके मण्डूकवर्षाभूषालूरप्लवदुर्दुराः श्रीगण्डूपति भेके वर्षाभ्वेकमठी दुलिः मद्गुरस्य प्रिया शृङ्गी दुर्नामा दीर्घकोशिका जयाशया जलाशया जलाधारास्तत्रागाधजलो हृदः आहावस्तु निपानं स्याद् उपकूपजलाशये पुंसेवान्दुः प्रहिः कूप उदपानं तु पुंसिवा नेमिस्त्रिकास्य बीनाहो मुखबन्धनमस्य यते पुष्करिण्यां तु खातं स्यादखातं देवखातकम् पद्माकरस्तडागोस्त्रीकासारः सरसीसरः वेशन्तः पल्बलं चाप्सरसो चाल्परसो sorry sorry sir वेशन्तः पल्बलं चाल्पसरो वापीतु दीर्घिका खेयं तु परिकाधारस्त्वम्भसां यत्र धारणं स्यादालबालमाबालमावापोचनदी सरित तरङ्गिणी धन्यवाद सर धन्यवाद एक्सेलेंट रेसिटेशन नारायण कृति नारायण कृति नारायण तरंगिणी शैवलिनी तटिनी रागिनी धुनी संतानः स्रोतस्वती द्वीपवती श्रवन्ती निम्नकापगा कूलं दशानिर्
धरणी रोधा वक्त्रा सरस्वती गंगा विष्णुपति जह्नुतनया सुरनं नगाः भागीरथी त्रिपथगा त्रिस्रोताभिश्वसूरपि कालिन्दी सूर्यतनया यमुना समनस्वतां देवा तु नर्मदा सोमोद्भवा मेखलकन्यकाम् करतो या सदा नीरा बाहुला सहितवाहिनी धन्यवादः। दृश्याद्विपाशास्तु विवाश्रयां चोणो हिरण्यवाह स्यात् कल्याणल्पा कृत्रिमा सरित धन्यवादः नारायण। This we just told today. Okay, धन्यवादः। धन्यवादः महोदय। So we will be discussing the meanings of Naraka Varga and Vari Varga in the next classes. Afterwards, I plan to go to do some exercises for the previous Vargas, and then we'll do some practice and then go for the test. Okay, we'll finish Prathama Kanda in a proper way and then go for a series of tests on Prathama Kanda. So we have announced the test for Swarga Varga. Everybody is ready, I understand. Similarly, we can announce the test for other Vargas also, slowly one by one, and we can do the tests. Now, there are many hands which are raised for chanting. Tomorrow we will definitely chant. I know we started late today. We will start it in the correct time from tomorrow. Depends on some questions in the Ashtadhyayi class. Swasti prajabhyah paripalayantan nyayena margena mahimahishah go brahmanebhyah shubhamastu nityam loka samasta sukhino bhavantu. Loka samasta sukhino bhavantu.